श्री हनुमद अष्टाविंशतिनाम स्तोत्रम्। ओम हनुमान अंजना सूनुः वायुपुत्रो महाबलः कपीन्द्रो पिंगलाक्षस्य लंकाद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनः निरञ्जनोज्जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ओम हनुमान अंजना सूनुः वायुपुत्रो महाबलः कपीन्द्रो पिंगलाक्षस्य लंकाद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनः निरञ्जनोज्जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ओम हनुमान अंजना सूनुः वायुपुत्रो महाबलः कपीन्द्रो पिंगलाक्षस्य लंकाद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनः निरञ्जनोज्जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ओम हनुमान अंजना सूनुः वायुपुत्रो महाबलः कपीन्द्रो पिंगलाक्षस्य लंकाद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनः निरञ्जनोज्जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ओम हनुमान अंजना सूनुः वायुपुत्रो महाबलः कपीन्द्रो पिंगलाक्षस्य लंकाद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनः निरञ्जनोज्जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ओम हनुमान अंजना सूनुः वायुपुत्रो महाबलः कपीन्द्रो पिंगलाक्षस्य
लङ्काद्वीपभयङ्करः प्रभञ्जनश्रुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरौ महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनौ निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेतामहासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ॐ हनुमान् अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षस्य लङ्काद्वीपभयङ्करः प्रभञ्जनश्रुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरौ महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनौ निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेतामहासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ॐ हनुमान् अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षस्य लङ्काद्वीपभयङ्करः प्रभञ्जनश्रुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरौ महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनौ निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेतामहासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ॐ हनुमान् अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षस्य लङ्काद्वीपभयङ्करः प्रभञ्जनश्रुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरौ महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनौ निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेतामहासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ॐ हनुमान् अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षस्य लङ्काद्वीपभयङ्करः प्रभञ्जनश्रुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरौ महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनौ निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेतामहासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ॐ हनुमान् अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षस्य लङ्काद्वीपभयङ्करः प्रभञ्जनश्रुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरौ महौषधगिरिर्हारी
वानरप्राणदायकः वागीशतारकशश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भासकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः